नवग्रहपीडापरिहारस्तोत्रम्। ग्रहाणामादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः। विषमस्थानसम्भूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा। हृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्रणवश्च महाद्युतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः। दीर्घचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशीर्षो महावक्त्रो दीर्घदंष्ट्रो महाबलः। आतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोथा सहस्रशः। उत्पातरूपी जगतां पीडां हरतु मे नमः।